श्रीमद्वाल्मीकि रामायणम् अयोध्याकाण्डम् 31 सर्गः। एवं श्रुत्वा ससंवादं लक्ष्मणः पूर्वमागतः बाष्पपर्याकुलमुखः शोकं सोढुम् अशक्नुवन् स भ्रातुः चरणौ गाढं निपीड्य रघुनन्दनः सीता उवाच अतियशां राघवं च महाव्रतं यदि गन्तुं कृता बुद्धिः वनं मृगगजायुधम् अहं त्वाम् अनुगमिष्यामि वनम् अग्रे धनुर्धरः मया समेतः अरण्यानि रम्याणि विचरिष्यसि पक्षिभिः मृगयूतैश्च सङ्गुष्ठानि समन्ततः न देवलोक आक्रमणं न अमरत्वम् अहं वृणे ऐश्वर्यं चापि लोकानां कामये न त्वया विना एवं ब्रुवाणः सौमित्रिः वनवासाय निश्चितः रामेण बहुभिः सान्त्वैः निषिद्धः पुनरब्रवीत् अनुज्ञातः तु भवता पूर्वमेव यदस्मि अहं किम् इदानीं पुनरपि क्रियते मे निवारणं यदर्थं प्रतिषेधो मे क्रियते गन्तुमिच्छतः एतद् इच्छामि विज्ञातुं संशयो हि मम अनग ततो अब्रवीत् महातेजा रामः लक्ष्मणम् अग्रतः स्थितं प्राग् गामिनं धीरं याचमानं कृत अंजलिं स्निग्धः धर्मरतः धीरः सततं सत्पथे स्थितः प्रियः प्राणसमः वश्यः विजयश्च सखा च मे मया अद्य सह सौमित्रे त्वयि गच्छति तद्वनं को भविष्यति कौसल्यां सुमित्रां वा यशस्विनी अभिवर्षति कामैः यः पर्जन्यः पृथिवीमिव स कामपाश पर्यस्तः महातेजा महीपतिः सा हि राज्यम् इदं प्राप्य नृपस्य अश्वपतेः सुधा दुःखितानां सपत्नीनां न करिष्यति शोभनं न भरिष्यति कौसल्यां सुमित्रां च सुदुःखितां भरतः राज्यमासाद्य कैकेय्यां पर्यवस्थितः ताम् आर्यां स्वयमेव इह राजा अनुग्रहेणेन वा सौमित्रे भरकौसल्यां उक्तम् अर्थम् अमुञ्चर एवं मयि च ते भक्तिः भविष्यति सुदर्शिता धर्मज्ञ गुरुपूजायां धर्मश्चापि अतुलः महान् एवं कुरुष्व सौमित्रे मत्कृते रघुनन्दन अस्माभिः विप्रहीणाय मातुः न भवेत् सुखम् एवमुक्तस्तु रामेण लक्ष्मणः श्लक्ष्णया गिरा प्रत्युवाच तदा रामं वाक्यकः वाक्यकोविदम् तवैव तेजसा वीर भरतः पूजयिष्यति कौसल्याब्ज सुमित्राब्ज प्रयतः नास्ति संशयः यदि दुस्तः न रक्षेत भरतः राज्यमुत्तमं प्राप्य दुर्मनसा वीर गर्वेण च विशेषतः तमहं दुर्मतिं क्रूरं वदिष्यामि न संशयः तत्पक्षानपि तान् सर्वान् त्रैलोक्यम् अपि किं तु सा कौसल्या बिभ्रियातार्या सहस्रं मद्विदान् अपि यस्याः सहस्रं ग्रामाणां सम्प्राप्तम् उपजीविनां तद् आत्मभरणे चैव मम मातुः तथैव च पर्याप्तां मद्विदानां च भरणाय मनस्विनी कुरुष्व मामनुचरं वैधर्म्यं न इह विद्यते कृतार्थः अहं भविष्यामि तव च अर्थः प्रकल्प्यते धनुरादाय स गुणं कनित्र पिटकादरः अग्रतस्ते गमिष्यामि पन्तानं तव दर्शयन् आहरिष्यामि ते नित्यं मूलानि च फलानि च वन्यानि च तथा अन्यानि स्वाहा अर्हाणि तपस्विना भवांस्तु सह वैदेह्या गिरिसानुशूरंस्यसे अहं सर्वं करिष्यामि जागृतः स्वपतश्च ते रामस्तु अनेन वाक्येन सुप्रीतः प्रत्युवाच तं व्रज आपृच्छस्व सौमित्रे सर्वमेव सुहृज्जनं ये च राज्ञः ददौ दिव्ये महात्मा वरुणः स्वयं जनकस्य महायज्ञे धनुषि रौद्रदर्शने अभेद्य कवचे दिव्ये तूणी च अक्षय सायकौ आदित्यविमलाभौ द्वौ खड्गौ हेम परिष्कृतौ सत्कृत्य निहितं सर्वं एतदाचार्य सद्मनि सर्वम् आयुधम् आधाय क्षिप्रम् आवृज लक्ष्मण स सुहृज्जनम् आमन्त्र्य वनवासाय निश्चितः इक्ष्वाकु गुरुम् आगम्य जग्राह आयुध उत्तमं रामाय
तद्दिव्यं राजशार्दूलः सत्कृतं माल्यभूषितं रामाय दर्शयामास सौमित्रिः सर्वमायुधं तमुवाच आत्मवान् रामः प्रीत्या लक्ष्मणमागतं काले त्वम् आगतः सौम्य काङ्क्षिते मम लक्ष्मण अहं प्रदातुमिच्छामि यदिदं मामकं धनं ब्राह्मणेभ्यः तपस्विभ्यः त्वया सह परन्तप वसन्ति इह दृढं भक्त्या गुरुषु द्विजसत्तमाः तेषामपि च मे भूयः सर्वेषां च उपजीविना वसिष्ठपुत्रं तु सुयज्ञम् आर्यं त्वम् आनय आशु प्रवरं द्विजानाम् अपि प्रयस्यामि वनं समस्तात् अभ्यर्च्य शिष्टान् अपरान् द्विजातीन् इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 31 सर्गः। सीतारामाभ्यां नमः। 32 सर्गः। ततः शासनमाज्ञाय भ्रातुः प्रियकरं हितं गत्वा स प्रविवेश आशु सुयज्ञस्य निवेशनं तं विप्रम् अग्नि अगारस्थं बन्धित्वा लक्ष्मणः अब्रवीत् सखे अभ्यागच्छ पश्य त्वं भीष्म दुष्करकारिणः। ततः सन्ध्याम् उपास्थाय गत्वा सौमित्रिणा सह रुद्धं स प्रविवेशत् लक्ष्म्या रम्यं रामनिवेशनं तमागतं वेदविदं प्राञ्जलिः सीतया सह सुयज्ञमभिचक्राम राघवः अग्निमिव अर्चितं जातरूपमयैः मुख्यैः अङ्गदैः कुण्डलैः शुभैः स हेमसूत्रैः मणिभिः केयूरैः वलयैरपि अन्यैश्च रत्नैर्बहुभिः काकुत्स्थः प्रत्यपूजयत् सुयज्ञं च स तदा उवाच रामः सीता प्रचोदितः हारं च हेमसूत्रं च भार्यायै सौम्य हारय रशनां च अथ सा सीता धातुमिच्छति ते सखी अङ्गदानि च चित्राणि केयूराणि शुभानि च प्रयच्छति सखी तुभ्यं भार्यायै गच्छति वनं पर्यङ्कम् अग्नि आस्तरणं नानारत्नविभूषितं तम् अपि इच्छति वैदेही प्रतिष्ठापयितुं त्वयि नागः शत्रुञ्जयः नाम मातुलो अयं ददौ मम तं ते निष्कसहस्रेण ददामि द्विजपुङ्गव इत्युक्तः सतो रामेण सुयज्ञः प्रतिगृह्य तत् रामलक्ष्मणसीतानां प्रयुयोज आशिष शिवाः अथ भ्रातरमव्यग्रं प्रियं रामः प्रियं वदं सौमित्रिं तमुवाच इदं ब्रह्मा इव त्रिदशेश्वरम् अगस्त्यं कौशिकं चैव तौ उभौ ब्राह्मणोत्तमौ अर्चया आहूय सौमित्रे रत्नैः सस्यमिव अम्बुभिः तर्पयस्व महाबाहो गोसहस्रेण राघव सुवर्णरजतैश्चैव मणिभिश्च महाधनैः कौसल्यां च ये आशीर्भिः भक्तः पर्युपतिष्ठति आचार्यः तैत्तिरीयाणाम् अभिरूपश्च वेदवित् तस्य यानं च दाशिश्च सौमित्रे सम्प्रदापय कौशेयानि च वस्त्राणि यावत् तुष्यति स द्विजः सूतश्चित्ररथश्च आर्यः सचिवः सुचिर उषितः तोषय येनं महार्घैश्च रत्नैः वस्त्रैर्धनैस्तथा पशुकाभिश्च सर्वाभिः गवां दशशतेन च ये च इमे कटकालापा बहवः दण्डमानवाः स्वाध्यायाय शीलत्वात् न अन्यत् कुर्वन्ति किञ्चन अलसाः स्वादुकामाश्च महतां चापि सम्मताः तेषाम् अशीतियानानि रत्नपूर्णानि दापय शालिवाः सहस्रं च 200 भद्रकांस्तथा व्यञ्जनार्थं च सौमित्रे गोसहस्रम् उपाकुरु मेखलीना महासङ्गः कौसल्यां समुपस्थितः तेषां सहस्रं सौमित्रे प्रत्येकं सम्प्रदापय अम्बा यथा नो नन्देत् च कौसल्या मम दक्षिणां तदा द्विजातिः तान् सर्वान् लक्ष्मण अर्चय सर्वशः ततः पुरुषशार्दूलः तद्धनं लक्ष्मणः स्वयं यथोक्तं ब्राह्मण इन्द्राणाम् अददात् धनदः यथा अथ अब्रवीत् बाष्पगलान् तिष्ठतश्च उपजीविनः स प्रदाय बहुद्रव्यं एकैकस्य उपजीविनम्
लक्ष्मणस्य च यद्वेश्म गृहं च यदिदं मम अशून्यं कार्यमेकैकं यावदागमनं मम इत्युक्त्वा दुःखितं सर्वं जनं तम् उपजीविनम् उवाच इदं धनाध्यक्षं धनम् आनीयथा मम ततो अस्य धनम् आजगृहुः सर्वे एव उपजीविनः स राशिः सुमहान् तत्र दर्शनीयः हि अदृश्यत ततः स पुरुषव्याघ्रः तद्धनं सह लक्ष्मणः द्विजेभ्यः बालवृद्धेभ्यः कृपणेभ्यः हि अदापयत् तत्र आसीत् पिङ्गलः गार्ग्यः त्रिजटः नाम वै द्विजः शतवृत्तिः वने नित्यं बालकुद्धाळलाङ्गली तं वृद्धं तरुणी भार्या बालानाधाय धारकान् अब्रवीद् ब्राह्मणं वाक्यं स्त्रीणां भर्ता हि देवता अपास्य फालं कुद्धालं कुरुष्व वचनं मम रामं दर्शय धर्मज्ञं यदि किञ्चिदवाप्स्यसि स भार्याया वच श्रुत्वा शाटीम् आच्छाद्य दुश्चदां स प्रातिष्ठत् पन्थानं यत्र रामनिवेशनम् भृगु अंगिरसमं दीप्त्या त्रिजटं जनसंसदि आपञ्चमायाः कक्ष्याया न एतं कश्चित् अवारयत् स राममासाद्य तदा त्रिजटः वाक्यमब्रवीत् निर्धनः बहुपुत्रो अस्मि राजपुत्र महाबल क्षतवृत्तिः वने नित्यं प्रत्यवेक्षस्व मामिति तम् उवाच ततो रामः परिहाससमन्वितं गवां सहस्रमपि एकं न च विश्राणितं मया परिक्षिपसि दण्डेन यावत् तावत् अवाप्स्यसे स शाटीं परितः कठ्यां सम्भ्रान्तः परिवेष्ट्य ताम् आविद्यदण्डं चिक्षेप सर्वप्राणेन वेगतः स तीर्त्वा सरयूपारं दण्डः तस्य कराच्युतः गोव्रजे बहुसाहस्रे पपात उक्षणसन्निधौ तं परिष्वज्य धर्मात्मा तस्मात् सरयूतटात् आनयामास ताः गावः त्रिजटस्य आश्रमं प्रति उवाच च सदा तदा रामः तं गार्ग्यम् अभिसान्त्वयन् मन्युः न खलु कर्तव्यः परिहासो हि अयं मम इदं हि तेजः तव यद्दुरत्ययं तदेव जिज्ञासितुम् इच्छता मया इमं भवान् अर्थम् अभिप्रचोदितः वृणीष्व किञ्चित् अपरं व्यवस्यसि ब्रवीमि सत्येन न ते स्म यन्त्रणं धनं हि यद्यत् मम विप्रकारणात् भवत्सु सम्यक् प्रतिपादनेन मया अर्जितं चैव यशस्करं भवेत् ततः स भार्यः त्रिजटः महामुनिः गवामनीकं प्रतिगृह्य मोदितः यशोबलप्रीति सुख उपबृंहिणीः तदाशिषः प्रत्यवदन् महात्मनः स चापि रामः प्रतिपूर्णपौरुषः महाधनं धर्मबलैः उपार्जितं नियोजयामास सुहृज्जने चिरात् यथार्हसम्मानवचः प्रचोदितः द्विजसुहृद्वृत्य जनो अथवा तदा दरिद्रभिक्षा आचरणश्च यो भवेत् न तत्र कश्चित् न बभूव तर्पितः यथार्थसम्मानन दानसम्भ्रमैः इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 32 सर्गः सीतारामाभ्यां नमः 33 सर्गः दत्त्वा तु सह वैदेह्या ब्राह्मणेभ्यः धनं बहु जग्मतुः पितरं द्रष्टुं सीतया सह राघवौ ततो गृहीते प्रेषाभ्यामशोभेतां तदा आयुधे मालादामभिः आसक्ते सीतया समलङ्कृते ततः प्रासादहर्म्याणि विमानशिखराणि च अभिरुह्य जनः श्रीमान् उदासीनः विलोकयत् न हि रत्याः सुशक्यन्ते गन्तुं बहुजन आकुलाः आरुह्य तस्मात् प्रासात् दीनाः पश्यन्ति राघवं पदातिं स अनुजं दृष्ट्वा स सीतं च जनाः तदा ऊचुः बहुजना वाचः शोकौपहतचेतसः यं यान्तम् अनुयाति स्म चतुरङ्गबलं महत् तम् एकं सीतया सार्धम् अनुयाति स्म लक्ष्मणः ऐश्वर्यस्य रसज्ञः सन् कामानां च आकरः महान् न इच्छति एव अनृतं कर्तुं वचनं धर्मगौरवात् या न शक्या पुरा द्रष्टुं भूतैः आकाशगैरपि ताम् अद्य सीतां पश्यन्ति
राजमार्गगता जनाः अङ्गराग उचितां सीतां रक्तचन्दनसेविनीं वर्षमुष्णं च शीतं च नेष्यति आशु विवर्णताम् अद्य नूनं दशरथः सत्त्वमाविश्य भाषते न हि राजा प्रियं पुत्रं विवासयितुमर्हति निर्गुणस्यापि पुत्रस्य कथं स्यात् विनिवासनं किं पुनः यस्य लोको अयं जितः वृत्थेन केवलम् आनृशंस्यम् अनुक्रोशः श्रुतं शीलं दमशमः राघवं शोभयन्ति एते षड्गुणाः पुरुषशवं तस्मात् तस्य उपघातेन प्रजाः परमपीडिताः औदकानीव सत्त्वानि ग्रीष्मे सलिलसंक्षयात् पीडितं सर्वं जगदस्य जगत्पतेः मूलस्य इव उपघातेन वृक्षः पुष्पफलोपगः मूलं हि एष मनुष्याणां धर्मसारः महाद्युतिः पुष्पं फलं च पत्रं च शाखाश्च अस्य इतरे जनाः ते लक्ष्मण इव क्षिप्रं सपत्न्यः सह बान्धवाः गच्छन्तम् अनुगच्छामः येन गच्छति राघवः उद्यानानि परित्यज्य क्षेत्राणि च गृहाणि च एकदुःखसुखारामम् अनुगच्छामः धार्मिकं सम् उद्धृत निदानानि परिध्वस्त अजिराणि च उपातधनधान्यानि हृतसाराणि सर्वशः रजसा अभ्यवकीर्णानि परित्यक्तानि दैवतैः मूषकैः परिधावद्भिः उद्बिलैः आवृतानि च अपेत उदकधूमानि हीनसम्मार्जनानि च प्रनष्टबालिका बलिकर्मे इज्यामन्त्रहोमजपानि च दुष्कालेन इव भग्नानि भिन्नभाजनवन्ति च अस्मत् त्यक्तानि कैकेयी वेश्मानि प्रतिपद्यतां वनं नगरमेव अस्तु येन गच्छति राघवः अस्माभिश्च पुरं सम्पद्यतां वनं बिलानि दंष्ट्रिणः सर्वे सानूनि मृगपक्षिणः त्यजन्तो अस्मद्भयात् भीता गजाः सिंहावनान्यपि अस्मत्यक्तं प्रपद्यन्तो सेव्यमानं त्यजन्तु च तृणमांसफल अधानां देशं व्यालं मृगद्विजं प्रपद्यतां हि कैकेयी सपुत्रा सखबान्धवैः राघवेण वयं सर्वे वने वत्स्याम निर्वृताः इत्येवं विविधा वाचः नानाजनसमीरिताः शुश्राव राघवः श्रुत्वा न विचक्रे अस्य मानसं सतो वेश्म पुनर्मातुः कैलासशिखरप्रभम् अविचक्राम धर्मात्मा मत्तमातङ्गविक्रमः विनीतवीरपुरुषं प्रविश्य तु नृपालयं ददश्च अवस्थितं दीनं सुमन्त्रम् अविदूरतः प्रतीक्षमाणो अभिजनं तदार्थम् अनार्थरूपः प्रहसन्निव अथ जगाम रामः पितरं दिदृक्षुः पितुर्निदेशं विधिवच्चिकीर्षुः तत्पूर्वमैक्ष्वाकसुतः महात्मा रामः गमिष्यन् नृपमार्तं आर्तरूपं व्यतिष्ठत प्रेक्ष्य तदा सुमन्त्रं पितुः महात्मा प्रतिहारणार्थं पितुर्निदेशेन तु धर्मवत्सलः वनप्रवेशे कृतबुद्धिनिश्चयः स राघवः प्रेक्ष्य सुमन्त्रमब्रवीत् निवेदयस्व आगमनं नृपाय मे इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 33 सर्गः सीतारामाभ्यां नमः। 34 सर्गः ततः कमलपत्राक्षः श्यामः निरुपमः महान् उवाच रामः तं सूतं पितुराख्याहि मामिति स रामप्रेषितः क्षिप्रं सन्तापकलुष इन्द्रियं प्रविश्य नृपतिं सूतः निःश्वसन्तं ददर्शः उपर्क्तम् इव आदित्यं भस्मच्छन्नमिव अनलं तटाकम् इव निस्तोयम् अपश्यत् जगदीपतिम् अबोध्य च महाप्राज्ञः परम आकुलचेतनं राममेव अनुशोचन्तं सूतः प्राञ्जलिः अब्रवीत् तं वर्धयित्वा राजानं पूर्वं सूतः जयाशिषा भयविक्लवया वाचा मन्दया श्लक्ष्णया अब्रवीत् अयं स पुरुषव्याघ्रः द्वारी तिष्ठति ते सुतः ब्राह्मणेभ्यः धनं दत्त्वा सर्वं चैव उपजीविनाम् स त्वां पश्यतु भद्रं ते रामः सत्यपराक्रमः सर्वान् सुहृदा अपृच्छ्य त्वां हि इदानीं दिदृक्षते
गमिष्यति महारण्यं तं पश्य जगदीपते वृतं राजगुणैः सर्वैः आदित्यम् इव रश्मिभिः स सत्यवाक्यः धर्मात्मा गाम्भीर्यात् सागरोपमः आकाश इव निष्पङ्गः नरेन्द्रः प्रत्युवाच तं सुमन्त्र आनय मेधारान् ये केचिद् इह मामकाः दारैः परिवृतः सर्वैः द्रष्टुमिच्छामि राघवं सो अन्तःपुरम् अतीत्य एव स्त्रियः ताः वाक्यमब्रवीत् आर्यः ह्वयति वः राजा गम्यतां तत्र माचिरम् एवमुक्ताः स्त्रियः सर्वाः सुमन्त्रेण नृप आज्ञया प्रचक्रमुः तद्भवनं भर्तुराज्ञाय शासनम् अर्धसप्तशताः तत्र प्रमदाः ताम्रलोचनाः कौसल्यां परिवार्यात शनैः जग्मुः धृतं व्रताः आगतेषु च दारेषु समवेक्ष्य महीपतिः उवाच राजा तं सूतं सुमन्त्र आनय मे सुतं स सूतः राममाधाय लक्ष्मणं मैथिलीं तथा जगाम अभिमुखः तूर्णं सकाशं जगतीपतेः स राजा पुत्रमायान्तं दृष्ट्वा च आरात् कृत अञ्जलिम् उत्पपात आसनात् तूर्णम् आर्तः स्त्रीजनसंवृतः सः अभिदुद्राववेगेन रामं दृष्ट्वा विशाम्पतिः तम् असम्प्राप्य दुःखार्तः पपात भुवि मूर्छितः तं रामः अभ्यपतत् क्षिप्रं लक्ष्मणश्च महारथः विसज्ञम् इव दुःखेन स शोकं नृपतिं तथा स्त्रीसहस्रनिनादश्च सञ्जज्ञे राजवेश्मनि हा राम इति सहसा ध्वनि मिश्रितः तं परिष्वज्य बाहुभ्यां तौ उभौ रामलक्ष्मणौ पर्यङ्के सीतया सार्धं रुदन्तः समवेशयन् अथ रामः मुहूर्तस्य लब्धसज्ञं महीपतिम् उवाच प्राञ्जलिः बाष्पशोकार्णवपरिप्लुतम् आपृच्छे त्वा महाराज सर्वेषाम् ईश्वरो असीनः प्रस्थितं दण्डकारण्यं पश्यत्वं कुशलेन मां लक्ष्मणं च अनुजानीहि सीता च अन्वेतु मां वनं कारणैर्बहुभिः तथ्यैः वार्यमाणौ न च इच्छतः अनुजानीहि सर्वान्नः शोकम् उत्सृज्यमानद लक्ष्मणं मां च सीतां च प्रजापतिरिव आत्मजान् प्रतीक्षमाणम् अव्यग्रम् अनुज्ञां जगतीपतेः उवाच राजा सम्प्रेक्ष्य वनवासाय राघवम् अहं राघव कैकेय्या वरदानेन मोहितः अयोध्यायां त्वमेव अद्य भव राजा निगृह्य माम् एवमुक्तः नृपतिना रामः धर्मप्रताम्बरः प्रत्युवाच अञ्जलिं कृत्वा पितरं वाक्यकोविदः भवान् वर्षसहस्राय पृथिव्या नृपते पतिः अहं तु अरण्ये वत्स्यामि न मे राज्यस्य काङ्क्षिता नवपञ्च वर्षाणि वनवासे विहृत्यते पुनः पादौ गृहीष्यामि प्रतिज्ञा अन्ते नराधिप रुदन् आर्तः प्रियं पुत्रं सत्यपाशेन संयुतः कैकेय्या चोद्यमानः तु मितः राजा तम् अब्रवीत् श्रेयसे वृद्धये तात पुनरागमनाय च गच्छस्व अरिष्टमव्यग्रह पन्तानम् अकुतो भयं न हि सत्यात्मनः तात धर्म अभिमनसः तव सन्निवर्तयितुं बुद्धिः शक्यते रघुनन्दन अद्य तु इदानीं रजनीं पुत्र मा गच्छ सर्वथा एक अहं दर्शनेन अपि साधु तावच्चरामि अहं मातरं मां च सम्पश्यन् वस इमाम् अद्य शर्वरीं तर्पितः सर्वकामैः त्वं श्वः कल्ये साधयिष्यसि दुष्करं क्रियते पुत्र सर्वथा राघव प्रिय त्वया हि मत्प्रियार्थं तो वनमेव एवम् उपाश्रितं न च एतत् मे प्रियं पुत्र शपे सत्येन राघव चन्नया चलितः तु अस्मि स्त्रिया भस्माग्निकल्पया वञ्चनाया तु लब्धा मे तां त्वं निस्तर्तुमिच्छसि अनया वृत्तसाधिन्या कैकेय्या अभिप्रचोदितः न च एतदाश्चर्यतमं यत्त्वं ज्येष्ठः सुतो मम अनृतकथं पुत्र पितरं कर्तुमिच्छसि अथ रामः तदा श्रुत्वा पितरार्थस्य भाषितं लक्ष्मणेन सह भ्रात्रा दीनः वचनमब्रवीत् प्रयास्यामि अवयान् अद्य गुणान् को मे श्वः तान् प्रदास्यति
आक्रमणमेव अतः सर्वकामैः अहं वृणे इयं स राष्ट्रा स जना धनधान्यसमाकुला मया विसृष्टा वसुधा भरताय प्रदीयता वनवासकृता बुद्धिः न च मे अद्य चलिष्यति यस्तु युद्धे वरः दत्तः कैकेय्यै वरदत्वया दीयतां निखिलेन एव सत्यः त्वं भव पार्थिव अहं निदेशं भवतः यथोक्तम् अनुपालयन् चतुर्दशसमावत्स्ये वने वनचरैः सह मामिमर्षः वसुमती भरताय प्रतीयताम् न हि मे काङ्क्षितं राज्यं सुखमात्मनि वा प्रियं यथा निदेशं कर्तुं वै तव एव रघुनन्दन अपगच्छतु ते दुःखं मा भूः बाष्पपरिप्लुतः न हि क्षुभ्यति दुर्दर्शः समुद्रः सरिताम्पतिः नैव अहं राज्यमिच्छामि न सुखं न च मेदिनी नैव सर्वान् इमान् कामान् न स्वर्गं न च जीवितुं त्वामहं सत्यमिच्छामि न अनृतं पुरुषर्षभ प्रत्यक्षं तव सत्येन सुकृतेन च ते शपे न च शक्यं मया तात स्थातुं क्षणमपि प्रभो सशोकं धारयस्व इमं न हि मे अस्ति विपर्ययः अर्तितो हि अस्मि कैकेय्या वनं गच्छ इति राघव मया च उक्तं व्रजामि इति तत्सत्यम् अनुपालये मा च उत्कण्ठां कृता च देव वने रंस्यामहे वयं प्रशान्तहरिणा कीर्णे नाना शकुनिनादिते पिता हि दैवतं तात देवतानामपि स्मृतं तस्मात् दैवतम् इत्येव करिष्यामि पितुर्वचः चतुर्दशसु वर्षेषु गतेषु नृपसत्तम पुनर्द्रक्ष्यसि मां प्राप्तं सन्तापो अयं विमुच्यतां येन संस्तम्भनीयो अयं सर्वः बाष्पकलः जनः सत्वं पुरुषशार्दूल किमर्थं विक्रियां गतः पुरं च राष्ट्रं च मही च केवला मया विसृष्टा भरताय दीयताम् अहं निदेशं भवतः अनुपालयन् वनं गमिष्यामि चिराय सेवितुं मया विसृष्टां भरतः महीमिमां स शैलखण्डां स पुरग उपकाननां शिवासु सीमासु अनुशास्तु केवलं त्वया यदुक्तं नृपते तथास्तु तत् न मे तथा पार्थिव दीयते मनः महत्सु कामेषु न च आत्मनप्रिये यथा निदेशे तव शिष्टसम्मते व्यभयितो दुःखं तव मत्कृते अनघ तद् अद्य नैव अनघ राज्यम् अव्ययं न सर्वकामान् वसुधां न मैथिली न चिन्तितं त्वामनृतेन योजयन् वृणीय सत्यं व्रतमस्तु ते तथा फलानि मूलानि च भक्षयन् वने गिरिं च पश्यन् सरितः सरांसि च वनं प्रविश्य एव विचित्रपादपं सुखी भविष्यामि तव अस्तु निर्वृतिः एवं स राजा व्यसन अभिपन्नः तापेन दुःखेन च पीड्यमानः आलिङ्ग्यपुत्रं सुविनिष्टसज्ञः भूमिं गतः नैव विचेष्ट किञ्चित् देव्यः समस्ताः रुरुदुः समेताः तां वर्जयित्वा नरदेवपत्नीं रुदन् सुमन्त्रो अभिजगाम मूर्छां हा हा कृतं तत्र बभूव सर्वम् इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 24 सर्गः सीतारामाभ्यां नमः। 35 सर्गः तथो निधूय सहसा शिरः निःश्वस्य स असकृत् पाणिं पाणौ विनिष्पिष्य दन्तान् कटकटाय च लोचने कोपसंरक्ते वर्णं पूर्व उचितं जगत् कोप अभिभूतः सहसा सन्तापम् अशुभं गतः मनस्समीक्ष्यमाणश्च सूतः दशरथस्य च कम्पयन्निव कैकेय्या हृदयं वाक्षरैः शितैः वाक्यवज्रैः अनुपमैः निर्बिन्दन् इव च अशुभैः कैकेय्याः सर्वमर्माणि सुमन्त्रः प्रत्यभाषत यस्याः तव पतिः त्यक्तः राजा दशरथः स्वयं भर्ता सर्वस्य जगतः सावरस्य चरस्य च न हि कार्यतमं किञ्चित् तव देवी इह विद्यते पतिग्नीं त्वाम् अहं मन्ये कुलग्नीम् अपि च अन्ततः यन्महेन्द्रम् इव अजय्यं दुष्प्रकम्प्यम् इव अचलं महोदधिम् इव अक्षोभ्यं सन्तापयसि कर्मभिः मा अवमंसा दशरथं भर्तारं वरदं पतिं भर्तुरिच्छाहीनारीणां पुत्रकोट्या विशिष्यते यथा वयः ही राज्यानि प्राप्नुवन्ति नृपक्षये इक्ष्वाकुकुलनाथे अस्मिन्
तं लोपयितुम् इच्छसि राजा भवतु ते पुत्रः भरतः शास्तु मेदिनीं वयं तत्र गमिष्यामः यत्र रामः गमिष्यति न च ते विषये कश्चित् ब्राह्मणो वस्तुमर्हति तादृशं त्वम् अमर्यादम् अद्य कर्म करिष्यसि नूनं सर्वे गमिष्यामः मार्गं रामनिषेवितं त्यक्ताया बान्धवैः सर्वैः ब्राह्मणैः साधुभिः सदा का प्रीतिः राज्यलाभेन तव देवी भविष्यति तादृशं त्वम् अमर्यादं कर्मं कर्तुं चिकीर्षसि आश्चर्यमिव पश्यामि यस्याः ते वृत्तम् ईदृशम् आचरन्त्या न विवृत्ता सद्यः भवती मेदिनी महाब्रह्मर्षिस्रष्टा वा ज्वलन्तः भीमदर्शनाः दिग्वाग्दण्डाः न हिंसन्ति रामप्रव्राजने स्थिताम् आम्रं चित्वा कुठारेण निम्बं परिचरेत्तु कः यश्च येनं पयसा सिञ्चेत् नैव अस्य मधुरः भवेत् आभिजात्यं हि ते मन्ये यथा मातुः तथैव च न हि निम्बात् स्रवेत् क्षौद्रं लोके निगदितं वचः तव मातुः असद्ग्राहं विद्म पूर्वं यथा श्रुतं पितुः ते वरदः कश्चित् ददौ वरम् अनुत्तमं सर्वभूतऋतं सस्मात् संज्ञे वसुधाधिपः तेन तिर्यगतानां च भूतानां विदितं वचः ततो जृम्भस्य शयने विरुताद् भूरिवर्चसः पितुः ते विदितः भावः सत तत्र बहुधा अहसत् तत्र ते जननी क्रुद्धा मृत्युपाशम् अभीप्सति हासं ते नृपते सौम्य जिज्ञासाम् इति च अब्रवीत् नृपश्च उवाच तां देवीं हासं शंसामि ते यदि ततो मे मरणं सद्यः भविष्यति न संशयः माता ते पितरं देवी पुनः कैकेयम् अब्रवीत् शंस मे जीव वा मा वा न मां त्वं प्रहसिष्यसि प्रियया च तथा उक्तः स कैकेयः पृथिवीपतिः तस्मै तं वरदाय अर्थं कथयामास तत्त्वतः ततः स वरदः साधु राजानां प्रत्यभाषत म्रियतां ध्वंसतां वा इयं मा शंसीः त्वं महीपते स तच्छ्रुत्वा वचः तस्य प्रसन्नमनसः नृपः मातरं ते निरस्य आशु विजहार कुबेरवत् तथा त्वमपि राजानं दुर्जन आचरिते पति असद्ग्राहम् इमं मोहात् कुरुषे पापदर्शिनी सत्यश्च अत्र प्रवादो अयं लौकिकः प्रतिभाति मा पितॄन् स मनुजायन्ते नराः मातरम् अङ्गनाः न एवं भव गृहाण इदं यदाह वसुधाधिपः भर्तुः इच्छाम् उपास्व इह जनस्य अस्य गतिर्भव मा त्वं प्रोत्साहिता पापैः देवराजसमप्रभं भर्तारं लोकभर्तारम् असद्धर्मम् उपादद न हि मिथ्या प्रतिज्ञातं करिष्यति तव अनगः श्रीमान् दशरथः राजा देवी राजीवलोचनः ज्येष्ठः वधान्यः कर्मण्यः स्वधर्मस्यापि रक्षिता जीवलोकस्य बलिरामः अभिषिच्यतां परिवादो हि ते देवी महान् लोके चरिष्यति यदि रामः वनं याति विहाय पितरं नृपं स्वराज्यं राघवः पातु भव त्वं विगतज्वरा न हि ते राघवात् अन्यः क्षमः पुरवरे वसन् रामे हि यवराज्यस्ते राजा दशरथः वनं प्रवेक्ष्यति महेश्वासः पूर्ववृत्तम् अनुस्मरन् इति सान्त्वैश्च तीक्ष्णैश्च कैकेयीं राजसंसदि भूयः संक्षोभयामास तु मन्त्रः तु कृताञ्जलिः नैव सा क्षुभ्यते देवी न च स्म परिधूयते न च अस्याः मुखवर्णस्य लक्ष्यते विक्रियास्तदा इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 35 सर्गः सीतारामाभ्यां नमः। 36 सर्गः ततः सुमन्त्रमैक्ष्वाकः पीडितोऽत्र प्रतिज्ञया स बाष्पम् अतिनिश्वस्य जगाद इदं पुनर्वचः सुसम्पूर्णा चतुर्विधबलाश्चमूः राघवस्य अनुयात्रार्थं क्षिप्रं प्रतिविधीयतां रूप आजीवाश्च वादिन्यः वणिजश्च महादनाः शोभयन्तु कुमारस्य वाहिनीः सुप्रसारिताः ये च येनम् उपजीवन्ति रमते च येश्च वीर्यतः तेषां बहुविधं दत्वा तानपि अत्र नियोजय आयुधानि च मुख्यानि नागराः शकटानि च आगच्छन्तु काकुस्थं व्याधाश्च अरण्यकोविदाः निघ्ननृगान् कुञ्जरांश्च
पिबंश्च अरण्यकं मधु नदीश्च विविधाः पश्यन् राज्यं संस्मरिष्यति धान्यकोशश्च यः कश्चित् धनकोशश्च मामकः तौ रामम् अनुगच्छेतां वसन्तं निर्जने वने यजन् पुण्येषु देशेषु विजृंश्च आप्तदक्षिणाः ऋषिभिश्च अपि संगम्य प्रवत्स्यति सुखं वने भरतश्च महाबाहुः अयोध्यां पालयिष्यति सर्वकामैः पुनः श्रीमान् रामः संसाध्यतामिति एवं ब्रुवति काकुस्ते कैकेय्या भयमागतं मुखं चापि अगमत् शोषं स्वरश्चापि व्यरुध्यथ सा विषण्णा च संत्रस्ता मुखेन परिशुष्यता राजानमेव अभिमुखी कैकेयी वाक्यमब्रवीत् राज्यं गतधनं साधो पीतम् अण्डं सुरामिव निरास्वाद्यतमं शून्यं भरतः न अभिपत्स्यते कैकेय्यां मुक्तलज्जायां वदन्त्याम् अतिदारुणं राजा दशरथः वाक्यम् उवाच आयतलोचनां वहन्तं किं तुदसि मां नियुज्य दुरी माम् अहिते अनार्ये कृत्यमारब्धं किं न पूर्वम् उपारुदः तस्य एतत् क्रोधसंयुक्तम् उक्तं श्रुत्वा वराङ्गना कैकेयी द्विगुणं क्रुद्धा राजानमिदमब्रवीत् तवेव वंशे सगरः ज्येष्ठपुत्रम् उपारुदत् असमञ्ज इति ख्यातं तथा अयं गन्तुमर्हति एवमुक्तः दिग् इत्येव राजा दशरथः अब्रवीत् व्रीडितश्च जनः सर्वः सा च तन्न न अवबुध्यथ तत्र वृद्धः महामात्रः सिद्धार्थः नामतः शुचिः बहुमतः राज्ञः कैकेयीमिदमब्रवीत् असमञ्जो गृहीत्वा तु क्रीडतः पतिधारकान् सरैवां प्रक्षिपन् अप्सु रमते तेन दुर्मतिः तं दृष्ट्वा रागराः सर्वे क्रुद्धा राजानमब्रुवन् असमञ्जं वृणीष्व एकम् अस्मान् वा राष्ट्रवर्धन तानुवाच ततो राजा किन्निमित्तम् इदं वयं ताश्चापि राज्ञा सम्पृष्टाः वाक्यं प्रकृत्योः अब्रुवन् क्रीडतस्तु एष नः पुत्रान् बालान् उद्भ्रान्तचेतसः सरैवां प्रक्षिपन् मौर्ख्यात् अतुलां प्रीतिम् अश्नुते स तासां वचनं श्रुत्वा प्रकृतीनां नराधिपः तं तत्याज अहितं पुत्रं तासां प्रियचिकीर्षया तं यानं शीघ्रमारोप्य स भार्यं स परिच्छदं यावज्जीवं विवास्यो अयम् इति तान् अन्वशात् पिता स फालपिटकं गृह्य गिरिदुर्गाणि अलोकयत् दिशः सर्वासु अनुचरन् स यथा पापकर्मकृत् इति एनम् अत्यजत् राजा सगरः वैसुधार्मिकः रामः किम् अकरोत् पापं येन एवम् उपरुद्यते न हि कञ्चन पश्यामः राघवस्य अगुणं वयं दुर्लभः हि अस्य निरयः शशाङ्कस्य इव कल्मषम् अथवा देवी त्वं कञ्चित् दोषं पश्यसि राघवे तम् अद्य ब्रूहि तत्त्वेन तदा रामः विवास्यते अदुष्टस्य हि संत्यागः सत्पथे निरतस्य च निर्दहेदपि शक्रस्य द्युतिं धर्मविरोधवान् तद् अलं देवी रामस्य श्रिया विगतया त्वया लोकतः अपि हि ते रक्ष्यः परिवादः शुभानने श्रुत्वा तु सिद्धार्थवचः राजा शान्ततरस्वरः शोक उपहतया वाचा कैकेयीमिदमब्रवीत् एतद्वचो न इच्छसि पापरूपे हितं न जानासि मम आत्मनः अथवा आस्थाय मार्गे कृपणं कुचेष्टा चेष्टा हिते साधुपथात् अपेथा अनुव्रजिष्यामि अहमद्य रामं राज्यं परित्यज्य सुखं धनं च सर्वे च राज्ञा भरतेन च त्वं यथा सुखं भुङ्क्ष्व चिराय राज्यम् इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 37 सर्गः सीतारामाभ्यां नमः 37 सर्गः महामात्रवचः श्रुत्वा रामः दशरथं तदा अभ्यभाषत वाक्यं तु विनयज्ञः विनीतवत् त्यक्तभोगस्य मे राजन् वन्येन जीवतः किं कार्यम् अनुयात्रेण त्यक्तसङ्गस्य सर्वतः यो हि दत्त्वा द्विपश्रेष्ठं कक्ष्यायां कुरुते मनः रज्जुस्नेहेन किं तस्य त्यजतः कुञ्जरोत्तमम् तथा मम सतां श्रेष्ठ किं द्वजिन्या जगत्पते सर्वाणि एव अनुजानामि चीराणि एव अनुयान्तु मे कनित्रपिटके च उभे सम् आनयत गच्छत 14 वनेवासं वर्षाणि वसतो मम अथ चीराणि कैकेयी स्वयमाकृत्य राघवम् उवाच परिदत्स्व इति जनौगे निरपत्रपा स चीरे पुरुषव्याघ्रः कैकेय्या प्रतिगृह्यते सूक्ष्मवस्त्रम् अविक्षिप्य
मुनिवस्त्राणि अवस्थः लक्ष्मणश्चापि तत्रैव विहाय वसने शुभे तापस आच्छादने चैव जग्राह पितुः अग्रतः अथ आत्मपरिधानार्थं सीता कौशेयवासिनी सम्प्रेक्ष्य चीरं सन्त्रस्ता पृशति वागुरामिव स व्यपत्रपमाणा इव प्रगृह्य च सुदुर्मनाः कैकेय्याः कुशचीरे ते जानकी शुभलक्षणा अश्रुसम्पूर्णनेत्रा च धर्मज्ञा धर्मदर्शिनी गन्धर्वराजप्रतिमं भर्तारम् इदमब्रवीत् कथं नु चीरं बध्नन्ति मुनयः वनवासिनः इति हि अकुशला सीता सामुमोह मुहुर्मुहुः कृत्वा कण्ठे स्मरसा चीरम् एकमाधाय पाणिना तस्थौ हि अकुशला तत्र व्रीडिता जनकात्मजा तस्याः तत्क्षिप्रमागत्य रामः धर्मभृताम्बरः चीरं बबन्ध सीतायाः कौशेयस्य उपरि स्वयं रामं प्रेक्षतु सीतायाः बध्नन्तं चीरमुत्तमम् अन्तःपुरचरा नार्यः मुमुचुः वारिनेत्रजम् ऊचुश्च परम आयत्ताः रामं ज्वलिततेजसं वत्स नैवं नियुक्ता इयं वनवासे मनस्विनी पितुर्वाक्यानुरोधेन गतस्य विजनं वनं तावद्दर्शनमस्याः नः सफलं भवतु प्रभो लक्ष्मणेन सहायेन वनं गच्छस्व पुत्रक न इयम् अर्हति कल्याणी वस्तुं तापसवत्मने कुरु नख याचनानां पुत्र सीता तिष्ठतु भामिनी धर्मनित्यः स्वयं स्थातुं न हि इदानीं त्वमिच्छसि तासाम् एवं विधाः वाचः शृण्वन् दशरथात्मजः बबन्ध एव तथा चीरं सीतया तुल्यशीलया चीरे गृह्यते तु तया स बाष्पः नृपतेः गुरुः निवार्य सीतां कैकेयीं वसिष्ठः वाक्यमब्रवीत् अतिप्रवृत्ते दुर्मेधे कैकेयी कुलपांसिनी वञ्चयित्वा तु राजानं न प्रमाणे अवतिष्ठसि न गन्तव्यं वनं देव्या सीतया शीलवर्जिते अनुष्ठास्यन्ति रामस्य सीता प्रकृता मानसाम् आत्मा हि दाराः सर्वेषां दारसङ्ग्रहवर्तिनाम् आत्मा अयमिति रामस्य पालयिष्यति मेदिनीम् अत यास्यति वैदेही वनं रामेण संगता वयम् अत्र अनुयास्यामः पुरं च इदं गमिष्यति अन्तपालाश्च यास्यन्ति स दारः यत्र राघवः सः उपजीव्यं राष्ट्रं च पुरं च स परिच्छदं भरतश्च शत्रुघ्नश्चीरवासा वनेचरः वने वसन्तं काकुस्थम् अनुवत्स्यति पूर्वजं ततः शून्यां गतजनां वसुधां प्रातपैः सख त्वमेका शादि दुर्वृत्ता प्रजानाम् अहिते स्थिता न हि तद्भविता राष्ट्रं यत्र रामो न भूपति तद्वनं भविता राष्ट्रं यत्र रामो निवत्स्यति न हि अदत्तां महीं पित्रा भरतः शास्तुमिच्छति त्वयि वा पुत्रवद वस्तुं यदि जातः महीपतेः यद्यपि त्वं क्षितितलात् गगनं च उपपतिष्यसि पितृवंश चरित्रज्ञः सः अन्यथा न करिष्यति तत्त्वया पुत्रगर्दिन्या पुत्रस्य कृतम् अप्रियं लोके न हि स विद्येत यो न रामम् अनुवृतः द्रक्ष्यसि अद्य एव कैकेयी पशुव्यालमृगद्विजान् गच्छतः सह रामेण पादपांश्च तद् उन्मुखान् अत उत्तमानि आभरणानि देहि सृषायै व्यपनीय चीरं न चीरमस्याः प्रविधीयते इति न्यवारयत्तद्वसनं वसिष्ठः एकस्य रामस्य वने निवासः त्वया वृतः कैकेयराजपुत्री विभूषिता इयं प्रतिकर्म नित्या वसतु अरण्ये सह राघवेण यानैश्च मुख्यैः परिचारकैश्च सुसंवृता गच्छतु राजपुत्री वस्त्रैश्च सर्वैः सहितैः विधानैः न इयं वृता ते वरसम्प्रदाने तस्मिन् तथा जल्पति विप्रमुखे गुरौ नृपस्य अप्रतिमप्रभावे नैव स्मर्सीता विनिवृत्तभावा प्रियस्य भर्तुः प्रतिकारकामा इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 37 सर्गः सीतारामाभ्यां नमः 38 सर्गः तस्यां चीरं वसानायां नाथवत्याम् अनाथवत् प्रचुक्रोश जनः सर्वाः
दिक् त्वां दशरथं तु इति तेन तत्र प्रणादेन दुःखितः स महीपतिः चिच्छेद जीविते श्रद्धां धर्मे यशसि च आत्मनः स निश्वस्य उष्णम् ऐश्वाकः तां भार्यामिदमब्रवीत् कैकेयी कुशचीरेण न सीता गन्तुमर्हति सुकुमारी च बाला च सततं च सुखौचिता न इयं वनस्य योग्या इति सत्यमाह गुरुर्मम इयं हि कस्यापि करोति किञ्चित् तपस्विनी राजवरस्य पुत्री या चीरमासादिजनस्य मध्ये स्थिता विसज्ञा श्रमणीव काचित् चीराणि अपास्यात् जनकस्य कन्या न इयं प्रतिज्ञा मम दत्तपूर्वा यथा सुखं गच्छतु राजपुत्रे वनं समग्रा सख सर्वरत्नैः आजीवनार्हेण मया नृशंसा कृता प्रतिज्ञा नियमेन तावत् त्वया हि बाल्यात् प्रतिपन्नमेतत् तन्मां दहेत् वेणुमिव आत्मपुष्पं रामेण यदि ते पापे किञ्चित् कृतम् अशोभनं रामेण यदि ते पापे किञ्चित् कृतम् अशोभनम् अपकारः कः इह ते वैदेह्याः दर्शितः अधमे मृगी इव उत्फुल्लनयना मृदुशीला मनस्विनी अपकारं कम् इव ते करोति जनकात्मजा ननु पर्याप्तमेवं ते पापे रामविवासनं किम् एभिः कृपणैः भूयः पातकैरपि ते कृतैः प्रतिज्ञातं मया तावत् त्वया उक्तं देवी शृण्वता रामं यदभिषेकाय त्वम् इह आगतम् अब्रवीः तत्तु एतत् समतिक्रम्य निरयं गन्तुमिच्छसि मैथिलीमपि याहि त्वम् ईक्षसे चीरवासिनी एवं ब्रुवन्तं पितरं रामः सम्प्रस्थितो वनम् अवाक्षिरसम् आसीनम् इदं वचनमब्रवीत् इयं धार्मिका कौसल्या मम माता यशस्विनी वृद्धा च अच्छुद्रशीला च न च त्वां देव गर्हते मया विहीनां वरद प्रपन्नां शोकसागरम् अदृष्टपूर्वव्यसनां भूयः सम्मन्तुम् अर्हसि पुत्रशोकं यथा न ऋच्ये त्वया पूज्येन पूजिता मां हि सञ्चिन्तयन्ति सा त्वयि जीवे तपस्विनी इमां महेन्द्रोपमजादगर्दिनी तथा विधातुं जननी मम अर्हसि यथा वनस्ते मयि शोककर्षिता न जीवितं यस्य यमक्षयं व्रजेत् इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 38 सर्गः सीतारामाभ्यां नमः 39 सर्गः रामस्य तु वच श्रुत्वा मुनिवेशधरं च तं समीक्ष्य सह भार्याभिः राजा विगतचेतनः न येनं दुःखेन सन्तप्तः प्रत्यवैक्षत राघवं न च येनम् अभिसम्प्रेक्ष्य प्रत्यभाषत दुर्मनाः स मुहूर्तम् इव असंज्ञः दुःखितश्च महीपतिः विललाप महाबाहो राममेव अनुचिन्तयन् मन्ये खलु मया पूर्वं विवत्सा बहवः कृताः प्राणिनः हिंसिता वापि तन्माम् इदम् उपस्थितं न तु एव अनागते काले देहाच्छवति जीवितं कैकेय्या क्लिश्यमानस्य मृत्युर्मम न विद्यते यो अहं पावकसङ्काशं पश्यामि पुरतस्थितं विहाय वसने सूक्ष्मे तापसात् छादमात्मजम् एकस्याः खलु कैकेय्याः कृते अयं विद्यते खिद्यते जनः स्वार्थे प्रयतमानायाः संचित्य निकृतिं तु इमाम् एवमुक्त्वा तु वचनं बाष्पेन विगत इन्द्रियः राम इति सकृदेव उक्त्वा व्याकर्तुं न शशाकसः संज्ञां तु प्रतिलभ्य एव मुहूर्तात् स महीपतिः नेत्राभ्यामश्रुपूर्णाभ्यां सुमन्त्रमिदमब्रवीत् औपवाक्यं रथं युक्त्वा त्वाम् आयाहि हयोतमैः प्रापय येन महाभागम् इतः जनपदात् परम् एवं मन्ये गुणवतां गुणानां फलमुच्यते पित्रा मात्रा च यत्साधुः वीरः निर्वास्यते वनं राज्ञः वचनमाज्ञाय सुमन्त्रः शीघ्रविक्रमः योजयित्वा ययौ तत्र रथम् अश्वैः अलङ्कृतं तं रथं राजपुत्राय सूतः कनकभूषितम् आचचक्ष्य अञ्जलिं कृत्वा युक्तं परमवाजिभिः राजा सत्वरमाहूय व्यापृतं वित्तसञ्चये उवाच देशकालज्ञः निश्चितं सर्वतः शुचिः वासांसि च वरार्हाणि भूषणानि महान्ति च वर्षाणि एतानि संख्याय वैदेह्याः क्षिप्रमाणय नरेन्द्रेण एव मुक्तः तु गत्वा कोशगृहं ततः प्रायच्छत् सर्वमाहृत्य सीतायै क्षिप्रमेव तत् सा सुजातानि वैदेही प्रस्थितावनं भूषयामास गात्राणि तैः विचित्रैः भूषणैः व्याराजयत वैदेही
वेश्म सुविभूषिता उद्यत अंशुमतः काले खं प्रवा इव विवस्वतः ताम्बुजाभ्यां परिष्वज्य श्वश्रूः वचनमब्रवीत् अनाचरन्तीं कृपणं मूर्ध्नि उपाग्राय मैथिलीम् असत्यः सर्वलोके अस्मिन् सततं सत्कृताः प्रियैः भर्तारं नानुमन्यन्ते विनिपातगतं स्त्रियः एष स्वभावः नारीणाम् अनुभूय पुरा सुखम् अल्पामपि आपदं प्राप्य दुष्यन्ति प्रजहति अपि असत्यशीलाः विकृताः दुर्गा अहृदयाः सदा असत्यः पापसङ्कल्पाः क्षणमात्रविरागिणः न कुलं न कृतं विद्या न दत्तं नापि सङ्ग्रहः स्त्रीणां गृह्णाति हृदयम् अनित्यहृदया हिताः साध्वीनां तु स्थितानां तु शीले सत्येषु ते स्थिते स्त्रीणां पवित्रं परमं पदिः एकः विशिष्यते स त्वया न अवमन्तव्यः पुत्रः प्रव्राजितः वनं तव देवसमः तु एष निर्धनः सदनो अपि वा विज्ञाय वचनं सीता तस्याः धर्मार्थसंहितं कृत्वा अञ्जलिम् उवाच इदं श्वश्रूम् अभिमुखे स्थिता करिष्ये सर्वमेव अहम् आर्या यद अनुशास्ति माम् अभिज्ञा अस्मि यथा भर्तुः वर्तितव्यं श्रुतं च मे न माम् असत् जनेन आर्या सम आनयितुम् अर्हति धर्माद् विचलितुं न अहम् अलं चन्द्रातिव प्रभा न अतन्त्री वाद्यते वीणा न अचक्रः विद्यते रथः न अपतिः सुखं येदेथ या स्यात् अपि शतात्मजा मितं ददाति हि पिता मितं भ्राता मितं सुतः अमितस्य तु दातारं भर्तारं का न पूजयेत् सा अहम् एवं गता श्रेष्ठा श्रुत धर्मपर अवरा श्रुतं धर्म पर अवरा आर्ये किम् अवमन्येयं स्त्रिया भर्ता हि दैवतं सीताया वचनं श्रुत्वा कौसल्या हृदयङ्गमम् शुद्धसत्त्वा मुमोच अश्रु सहसा दुःखहर्षजं तां प्राञ्जलिः अभिप्रेक्ष्य मातृमध्ये अतिसत्कृतां रामः परमधर्मात्मा मातरं वाक्यमब्रवीत् अम्ब मा दुःखिता भूत्वा पश्येहे त्वं पितरं मम क्षयो अपि वनवासस्य क्षिप्रमेव भविष्यति सुप्तायाः ते गमिष्यन्ति नववर्षाणि पञ्च च समग्रम् इह सम्प्राप्तं मां रक्षसि सुहृद्व्रतम् एतावद् अभिनीता अर्थमुक्त्वा च रजनीं वचः त्रयः शत अर्धाहि ददर्श अवेक्ष्य मातरः ताः चापि च तथा एव आर्ताः मातृः दशरथात्मजः धर्मयुक्तम् इदं वाक्यं निजगाद कृताञ्जलिः संवासात् पुरुषं किञ्चित् अज्ञानादपि यत्कृतं तन्मे उपजानीत सर्वाश्च आमन्त्रयामि वः वचनं राघवस्य एतद् धर्मयुक्तं समाहितं शुश्रूः ताः स्त्रियः सर्वाः शोक उपगतचेतसः जज्ञे अथ तासां सन्नादः क्रौञ्चीनाम् इव निस्वनः मानवेन्द्रस्य भार्याणाम् एवं वदति राघवे मुरजपाणव मेघघोषवत् दशरथवेश्म बभूव यत्पुरा विलपित परिदेवना आकुलं व्यसनगतं तदभूत् सुदुःखितम् इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 49 सर्गः सीतारामाभ्यां 40 सर्गः अथ रामश्च सीता च लक्ष्मणश्च कृत अञ्जलिः उपसंगृह्य राजानं चक्रुः दीनाः प्रदक्षिणं तं चापि समनुज्ञाप्य धर्मज्ञः सह सीतया राघवः शोकसम्मूढः जननीम् अभ्यवादयत् अन्वक्षं लक्ष्मणः भ्रातुः कौसल्याम् अभ्यवादयत् अपि मातुः सुमित्रायाः जग्राह चरणौ पुनः तं वन्दमानं रुदती माता सौमित्रम् अब्रवीत् हितकामा महाबाहुं मूर्ध्नि उपाग्राय लक्ष्मणं शिष्टः त्वं वनवासाय अनुरक्तः सुहृज्जने रामे प्रमादं मा कार्षीः पुत्र भ्रातरी गच्छति व्यसनी वा समृद्धो वा गतिः एष तव अनघ एष लोके सतां धर्मः यज्ज्येष्ठ वशगः भवेत् इदं हि वृत्तम् उचितं कुलस्य अस्य सनातनं दानं दीक्षा च यज्ञेषु तनुत्यागः मृदेषु हि लक्ष्मणं तु एवमुक्त्वा असौ संसिद्धिं
प्रियराघवं सुमित्रा गच्छ गच्छ इति पुनः उवाच तं रामं दशरथं विद्धि मां विद्धि जनकात्मजाम् अयोध्याम् अटवीं विद्धि गच्छ तात यथा सुखं ततः सुमन्त्रः काकुत्स्थं प्राञ्जलिः वाक्यम् अब्रवीत् विनीतः विनयज्ञश्च मातलिः वासवं यथा रथमारोह भद्रं ते राजपुत्र महायशः क्षिप्रं त्वां प्रापयिष्यामि यत्र मां राम वक्ष्यसे 14 वर्षाणि वस्तव्यानि वने त्वया तानि उपक्रमितव्यानि यानि देव्या प्रचोदितः तं रथं सूर्यसङ्काशं सीता हृष्टेन चेतसा आरुरोह कृत्वा अलङ्कारमात्मनः वनवासं हि संख्याय वासांसि आभरणानि च भर्तारमनुगच्छत्यै सीतायै श्वशुरः ददौ तथा एव आयुधजातानि भ्रातृभ्यां कवचानि च रथोपस्थे प्रविन्यस्य सचर्म कठिनं च यत् अतः ज्वलनसङ्काशं चामीकरविभूषितं तम् आरुरुहुतुः तूर्णं भ्रातरौ रामलक्ष्मणौ सीता तृतीयान् आरूढान् दृष्ट्वा रथम् अचोदयत् सुमन्त्रः सम्मतान् अश्वान् वायुवेगसमाञ्जवे प्रयाते तु महारण्यं चिररात्राय राघवे बभुव नगरे मूर्छा बलं मूर्छा जनस्य च तत्समाकुलसम्भ्रान्तं मत्तसङ्कुपितद्विपं हयसिञ्चितनिर्घोषं पुरम् आसीत् महास्वनं ततः स बालवृद्धा सा पुरी परमपीडिता राममेवाभिदुद्राव घर्मार्थः सलिलं यथा पार्श्वतः पृष्ठतश्चापि लम्बमानाः तदुन्मुखाः बाष्पपूर्णमुखाः सर्वे तमूचुः वृषनिस्वनाः संयच्छ वाजिनां रश्मीन् सूतयाहि शनैः मुखं द्रक्ष्याम रामस्य दुर्दर्शं नः भविष्यति आयसं हृदयं नूनं राममातुः असंशयं यद्देव गर्भप्रतिमे वनं याति न विद्यते कृतकृत्या हि वैदेही छाया इव अनुगतापतिं न जहाति रथा धर्मे मेरुम् अर्कप्रभा यथा अहो लक्ष्मणसिद्धार्थः सततं प्रियवादिनं भ्रातरं देवसङ्काशं यः त्वं परिचरिष्यसि महति एषा हिते बुद्धिः एष च अभ्युदयः महान् एष स्वर्गस्य मार्गश्च यद् एनम् अनुगच्छसि एवं वदन्तः ते सोढुं न शेकुः बाष्पमागतं नराः तम् अनुगच्छन्ति प्रियम् इक्ष्वाकुनन्दनम् अथ राजावृतः स्त्रीभिः दीनचेतनः निर्जगाम प्रियं पुत्रं द्रक्ष्यामि इति ब्रुवन् गृहात् शुश्रुवे च अग्रतः स्त्रीणां रुदतीनां महास्वनः यथा नादः करेणूनां बद्धे महती कुञ्जरे पिता हि राजा काकुत्स्थः श्रीमान् सन्नः तदा बभौ परिपूर्णः शशिकाले गृहेण उपप्लुतो यथा स च श्रीमान् अचिन्त्यात्मा रामः दशरथात्मजः सूतं संचोदयामास त्वरितं बाह्यताम् इति रामः याहीति तं सूतं तिष्ठ इति च जनः तथा उभयं न अशकत्सूतः कर्तुम् अध्वनि चोदितः निर्गच्छति महाबाहो रामे पौरजन अश्रुभिः पतितैः अव्यवहितं प्रणनाश महीरजः रुदित अश्रुपरिद्यूनं हाहाकृतम् अचेतनं प्रयाणे राघवस्य आसीत् पुरं परमपीडितं शुश्रावनयनैः स्त्रीणाम् अस्रम् आयाससम्भवम् मीनच्छंक्षोभचलितैः सलिलं पङ्कजैरिव दृष्ट्वा तु नृपतिः श्रीमान् एकचित्तगतं पुरं निपपात एव दुःखेन कृत्तमूलैव द्रुमः ततो हलहलाशब्दः जज्ञे रामस्य पृष्ठतः नराणां प्रेक्ष्य राजानं सीदन्तं वृषदुःखितं हा राम इति जनाः केचित् राममाथा इति च अपरे अन्तःपुरसमृद्धं च क्रोशन्तं पर्यदेवयन् अन्वीक्षमाणः रामस्तु विषण्णं भ्रान्तचेतसं राजानं मातरं चैव ददर्श अनुगतौ पथि स बद्धैव पाशेन किशोरः मातरं यथा धर्मपाशेन संयुक्तः प्रकाशं न अभ्युदैच्छत पदातिनौ च या अनार्हौ दुःखार्हौ सुख उचितौ दृष्ट्वा संचोदयामास शीघ्रं याहीति सारथिं न हि तत्पुरुषव्याघ्रः दुःखजं दर्शनं पितुः मातुश्च सहितुं शक्तः तोत्रैः नुन्न इव द्विपः प्रत्यागारम् इव आयान्ति स वत्सावत्सकारणात् बद्धवा वत्सा यथा धेनु राममाता अभ्यधावत तथा रुदन्तीं कौसल्यां रथं तम् अनुधावति क्रोशन्तीं राम राम इति हा सीते लक्ष्मण इति च रामलक्ष्मणसीतार्थं स्रवन्तीं वारिनेत्रजम्
असकृत्प्रैच्छद स तं नृत्यन्तीमिव मातरं तिष्ठ इति राजा चुक्रोश याहीति राघवः सुमन्त्रस्य बभूव आत्मा चक्रयोरिव च अन्तरा न अश्रौषं यदि राजानम् उपालब्धो अपि वक्ष्यसि चिरं दुःखस्य पापिष्टम् इति रामः तम् अब्रवीत् स रामस्य वचः कुर्वन् अनुज्ञाप्य च तं जनं व्रजतो अपि हयान् शीघ्रं चोदयामास सारथिः न्यवर्तत जनः राज्ञः रामं कृत्वा प्रदक्षिणं मनसा अपि आशुवेगेन न न्यवर्तत मानुषं यम् इच्छेत् पुनरायातं नायेनं दूरमनुव्रजेत् इति अमात्याः महाराजम् ऊचुः दशरथं वचः तेषां वचः सर्वगुणोपपन्नः प्रस्विन्नगात्रः प्रविषण्णरूपः निशम्य राजा कृपणः सभार्यः व्यवस्थितः तं सुतम् ईक्षमाणः इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 40 सर्गः। सीतारामाभ्यां नमः।